13ನೆಯ ದಶಕ. ಹಿರಣ್ಯಾಕ್ಷಂ ತಾವದ್ವರದ ಭವದನ್ವೇಷಣಪರಂ ಚರಂತಂ ಸಾಂವರ್ತೆ ಪಯಸಿ ನಿಜ ಜಂಘಾಪರಿಮಿತೆ ಭವದ್ಭಕ್ತೋ ಗತ್ವಾ ಕಪಟಪಟುಧೀರ್ನಾರದಮುನಿಃ ಶನೈರುಚೇ ನಂದನ್ ಧನುಜಮತಿ ನಿಂದನ್ಸ್ತವ ಬಲಂ. समायावी विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासा वितिसमुनिना दर्शितपथः भवन्तं सम्प्रापद्धरणिधरमुद्यन्तमुदकात्। अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरक्तैर्विध्यन्तं दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंश्र शिरसि चकितां स्वेन महसां पयोधावाधाय प्रसभमुदयुङ्क्थामृधविधौ। गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदो नियुद्धेन क्रीडन् घटघटरवोद्घुष्टवियता रणालोकौत्सुक्यान्मिलति सुरसङ्घे द्रुतममुं निरुन्ध्यः सन्ध्यातः प्रथममिति धात्रा जगदिशे। गदोन्मर्दे तस्मिंस्तव खलु गदायां दितिभुवो गदाघाताद् भूमौ झटिति पतितायामहबोः मृदुस्मेरास्यस्त्वं धनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि दधानोरुरुचिषे। ततः शूलं कालप्रतिमरुषिदैत्ये विसृजति त्वयि छिन्दत्येतत् करकलितचक्रः प्रहरणात् समारुष्टो मुष्ट्या स खलु वितुदंस्त्वां समतनोत् गलन्माये मायास्त्वयिखिलजगन्मोहनकरीः। भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे विततघनरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्तमसुरं स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः। महाकायः सोऽयं तव करसरोजः प्रमथितो गलद्रक्तो वक्त्रादपतदृशिभिश्लाघितहतिः तदा त्वामुद्दामप्रमदभरविद्योतिहृदया मुनीन्द्रः सान्द्राभिः स्तुतिभिरनुवन्नध्वरतनुम्। त्वचिच्छन्दोरोमस्वपि कुशगणश्चक्षुषि घृतं चतुर्होतारोऽङ्घ्रौ सृगपि वदने चोदर इडा ग्रहजिह्वायां ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यं वरदगलदेशेऽप्युपसदः। मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो। निरुन्द्य रोगं मे सकलमपि वातालयपते।